अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपरब्रह्मणे नमः। प्रणादगौतमादिभ्यः तर्कविद्यासम्प्रदायकर्तृभ्यः वंशभ्यः नमो महद्भ्यो गुरुभ्यः। चूडामणिभ्यः वलयकृतवासिभिः भवो भूतकृत्याय लीलाकार्य इदानीं चिन्तनावसरम्। आकाशम् आकाश आकाशस्य विज्ञेयः शब्दो वैशेषिको गुणः इति कार्यम्। आकाशस्य शब्दः वैशेषिकगुणः विज्ञेयः। आकाशशब्दः आकाशस्य वैशेषिकः गुणः इति कार्यम् उक्तमस्ति। आकाशकालविषाम् एकव्यक्तित्वात् आकाशत्वादिकं न जातिः। आकाशः कालः अथ च दिक्। आकाशकालविषाम् एकव्यक्तित्वात् तत्र आकाशत्वं वा कालत्वं वा दिक्त्वं वा न जातिः। तथा च आकाशत्वं किं भवति इत्युक्ते किन्तु आकाशत्वं शब्दाश्रयत्वम् एव भवति। आकाशत्वम् इत्युक्ते शब्दाश्रयत्वम् इति स्वीकरणीयम्। वैशेषिकः गुणः इति किमर्थम् उक्तम्? वैशेषिकः इति कथनं तु विशेषगुणान्तरव्यवच्छेदाय आकाशे शब्दातिरिक्तम् अन्यत् विशेषगुणं किञ्चिदपि कोऽपि नास्ति इति गुणान्तरव्यवच्छेदार्थं वैशेषिकः गुणः तत्र उक्तमस्ति। एतेन प्रमाणम् अपि दर्शितम्। एवम् उद्देश्यते शब्दत्वं तत्र प्रमाणेन सिद्ध्यति। तत्र प्रमाणमपि दर्शितमेव आसीत्। आकाशस्य गुणः शब्दः इति तत्र दर्शितमस्ति। शब्दः अस्माभिः इदानीं ग्रन्थकारः कथं साधयति इति चेत् प्रथमं शब्दं गुणः इति, शब्दं विशेषगुणः इति, स्पर्शत्वात् इति अनुमानेन तदा स्पर्शवत् एव इदानीम् अस्माकं शब्दः अपि विशेषगुणः अपि साधयति। तत्र द्रव्यसमवेदित्वमपि साधयति। तत्र अन्यद्रव्येषु तत्र अन्तर्भावः नास्ति इत्यपि साधयति। तदनन्तरम् आकाशस्य द्रव्यत्वम् अतिरिक्तं द्रव्यं साधयति। इदानीं पश्यामः। शब्दः गुणः चक्षुर्ग्रहण अयोग्य बहिरिन्द्रियग्राह्य जातिमित्यात् स्पर्शवत्। शब्दः पक्षः गुणत्वं साध्यते चक्षुग्रहण अयोग्य बहिरिन्द्रिय ग्राह्य जातिमत्वात् इति हेतुः स्पर्शवत् इति तत्र दृष्टान्तम् अस्ति। चक्षुग्रहण स्पर्शवत् दृष्टान्ते पश्यामः। चक्षुग्रहण अयोग्यता चक्षुषा न गृह्यते। स्पर्शः चक्षुषा गृह्यते वा इत्युक्ते न गृह्यते। तदेव यदा स्पर्शवदेव शब्दः अपि चक्षुषा गृह्यते वा इति चेत् न गृह्यते। बहिरिन्द्रियग्राह्य जातिमत्वात् स्पर्शः बहिरिन्द्रियेण त्वगिन्द्रियेण स्वीक्रियते वा ग्राह्यते वा न वा स्वीक्रियते। तथैव शब्दः अपि बहिरिन्द्रियेण श्रोत्रेण ग्राह्यते। अतः तत्र एवं साध्यते यदा स्पर्शः विशेषः गुणः तदेव शब्दः अपि विशेषः गुणः। यतः चक्षुः ग्रहणायोग्यत्वं तत्र वर्तते, बहिरिन्द्रियग्राह्य जातिमत्वमपि वर्तते इति तत्र शब्दः शब्दस्य गुणत्वं तदपि विशेषगुणत्वं स्पर्शवत् इति उदाहरणेन दृष्टान्तेन ग्रन्थकारः वदति। शब्दः द्रव्यसमवेतः गुणत्वात् संयोगवत् इत्यनुमानेन द्रव्यसमवेतत्वसिद्धिः इत्यर्थः। शब्दः द्रव्यसमवेतः। यदा शब्दः गुण इति गुणः इति साधितं, गुणाः कुत्र वर्तन्ते? गुणाः कर्मणि च गुणकर्मणि ते तौ कुत्र वर्तन्ते? गुणकर्मणि ते तु वर्तन्ते द्रव्ये एव। केन सम्बन्धेन वर्तन्ते? समवायसम्बन्धेन। द्रव्ये गुणाः समवायसम्बन्धेन वर्तन्ते, द्रव्ये कर्मक्रियाश्च समवायसम्बन्धेन। यदा गुणत्वं साधितं तदा तु द्रव्यसमवेतत्वं साधितमेव भवति। संयोगः इति दृष्टान्तेन दत्तं। संयोगः अपि गुणः एव।
शब्दः अष्टद्रव्यादिभिः अतिरिक्तद्रव्याश्रितः इति इदानीं अस्माभिः साधनीयमस्ति। शब्दस्य गुणत्वं विशेषगुणत्वम् उक्तं, तदनन्तरं तत्र द्रव्यसमवेतत्वमपि उक्तम्। इदानीं अन्यक्लुप्तेषु द्रव्येषु तस्य अन्तर्भावः अस्ति वा न वा, कर्तुं शक्यते वा न वा इति अस्माभिः द्रष्टव्यमस्ति। यदा तत्र उक्तं शब्दो न स्पर्शवद् विशेषगुणः अग्निसंयोग असमवायिकारणकत्वाभावे सति अकारणगुणपूर्वक प्रत्यक्षत्वात् सुखवत् इति अनुमानं तत्र सिद्धान्तवादिना उक्तं। शब्दः न स्पर्शवद् विशेषगुणः, स्पर्शवद् विशेषगुणः न, स्पर्शवत् विशेषगुणाभावः तत्र पक्ष्यवर्तते। शब्दः पक्षः, स्पर्शवद् विशेषगुणाभावः तत्र साधनीयमस्ति। अग्निसंयोग असमवायिकारणकत्वाभावे सति अकारणगुणपूर्वकत्वे सति प्रत्यक्षत्वात् इति तत्र हेतुः। सुखवत् इति तत्र दृष्टान्तमस्ति। शब्दः न स्पर्शवद् विशेषगुणः, स्पर्शवद् विशेषगुणः इत्युक्ते कः अर्थः? येषु द्रव्येषु स्पर्शः वर्तते ते स्पर्शवन्तः खलु, स्पर्शवन्तः ते भवन्ति। येषु द्रव्येषु शब्दः ये स्पर्शः वर्तते, येषु द्रव्येषु स्पर्शः वर्तते, पृथिव्यां स्पर्शः वर्तते, जले स्पर्शः वर्तते, तेजसि स्पर्शः वर्तते, वायौ च स्पर्शः। स्पर्शवन्तः ये इत्युक्ते पृथिवी, अप्, तेजः, वायु, चतुर्षु अपि तत्र स्पर्शः वर्तते। अतः स्पर्शवद् विशेषगुणवत्वं तत्र स्पर्शवद् गुणवत् विशेषगुणत्वाभावः अस्माभिः साधनीयः। शब्दः पृथिव्यां वर्तते वा न, जले वर्तते वा न, शब्दः तेजसि वर्तते वा, तेजस्वी वर्तते वा न, शब्दः वायु वर्तते वा न। अतः शब्दः स्पर्शवद् विशेषगुणः न भवति। स्पर्शवद् विशेषगुणः इति येषां स्पर्शः तेषां विशेषगुणः, स्पर्शवद् विशेषगुणः स्पर्शवतां विशेषगुणः इत्यपि वक्तुं शक्यते पृथिवी जलं तेजः। अतः इदानीं किं साधितं? दिव्यां वा, जले वा, तेजसि वा, वायौ वा शब्दः नास्ति इति स्पर्शवद् विशेषगुणः। तत्र हेतुः किं वर्तते? अग्निसंयोग असमवायिकारणकत्वाभावे सति। अग्निसंयोगः इत्युक्ते विजातीय तेजस्संयोगेन पाकः भवति इति तत्संयोगः। तेजस्संयोगः अग्निसंयोगः। अग्निसंयोगः इत्युक्ते विजातीय तेजस्संयोगः यत्र असमवायिकारणकत्वं तत्र नास्ति। असमवायिकारणकत्वं यत्र यत्र पाकः जायते तत्र अग्निसंयोग तेजस्संयोगः असमवायिकारणत्वं। यत्र अग्निसंयोगः असमवायिकारणत्वेन न वर्तते, शब्दः अग्निसंयोगेन पाकेन जायते वा न, अग्निसंयोगः तत्र असमवायिकारणत्वं वर्तते वा इत्युक्ते तद् नास्ति। अतः अग्निसंयोग असमवायिकारणकत्वाभावमपि वर्तते। न स्पर्शवद् विशेषगुणः, अर्थात् स्पर्शवद् विशेषगुणाभावः अपि वर्तते शब्दः साध्यते। तत्र अकारणगुणपूर्वकम् इत्युक्ते तस्य अर्थं किं भवति? अकारणगुणपूर्वकम् अवयवस्य गुणेन अवयवनि गुणाः भवन्ति। यथा कपाले ये गुणाः सन्ति ते एव घटेषु रूपं वा रसं वा गन्धः वा किमपि यः अवयवे भवति, परमाणु भवति, अवयवे भवति, ते एव गुणाः अवयविनपि भवन्ति। तत् एतत् सिद्धान्तः। अतः तेषां कारणम् अवयवः, अवयविनः उत्पत्तेः कारणम् अवयवाः।
ते भवन्ति कारणगुणपूर्वकाः इति। तेभ्यः भिन्नाः येषां कारणम् अवयवाः न भवन्ति ते अकारणगुणपूर्वकाः। शब्दः शब्दः पाकेन भवति वा अग्निसंयोगेन न भवति। शब्दस्य कारणं किं भवति? शब्दस्य किं कारणं भवति? इदानीं पर्यन्तम् अस्माभिः गगनं न साधितं, तथापि गगनमिति चिन्तयामः। सः तु नित्यः पदार्थः। नित्यः पदार्थेषु पाकः न भवति। यावत् पर्यन्तं तत्र वर्तमानः गुणः न नश्यति, अन्यत् नूतनं तत्र उत्पादितुं न शक्यते खलु। नित्यः शब्दः, अतः नित्येषु सः कारणं न भवति तत्र। अतः अकारणगुणपूर्वकः भवति शब्दः। अतः शब्दः न स्पर्शवद्विशेषगुणः। स्पर्शवद्विशेषगुणः नास्ति। यतः पृथिव्यां नास्ति, तेजसि नास्ति, जले नास्ति, वायौ च नास्ति। स्पर्शाः यत्र यत्र भवन्ति, स्पर्शः गुणः यत्र यत्र भवन्ति तत्र शब्दः नास्ति। अतः स्पर्शवद्विशेषगुणः नास्ति। स्पर्शवद्विशेषगुणाभावः साधितं। यतः हेतुः अग्निसंयोग असमवायिकारणगत्वाभावे सति। पाकजं नास्ति, अतः तेजस्संयोग असमवायिकारणत्वं नास्ति। शब्दे तदपि वर्तते। अकारणगुणपूर्वकं वर्तते। अकारणगुणपूर्वकत्वे सति प्रत्यक्षत्वात् तत्र प्रत्यक्षमस्यात्। शब्दः प्रत्यक्षं भवति खलु। श्रोत्रेन्द्रियेण प्रत्यक्षं शब्दस्य प्रत्यक्षं भवति। अतः प्रत्यक्षत्वात् सुखवत् दृष्टान्तः। सुखम् अपि स्पर्शवद् विशेषरूपः नास्ति। यतः सुखं आत्मनि जायते। सुखं परमा आत्मनि अवयवः एव नास्ति। अवयविनि तत्र कारणत्वमपि तत्र नास्ति। आत्मनि जायते सुखरूपे। अतः स्पर्शवद्विशेषगुणः अपि नास्ति। सुखमपि पृथिव्यां न उत्पद्यते। जले पृथिव्या न उत्पद्यते, जलेन न उत्पद्यते, तेजसा न उत्पद्यते, वायवपि न उत्पद्यते। सुखं तु आत्मनि उत्पद्यते। अतः न स्पर्शवद्विशेषगुणः सुखे भवति। अग्निसंयोगः सुखे तु पाककर्म तु नास्ति, पाकं नास्ति। अतः तदपि अग्निसंयोगः तेजस्संयोगः अपि तत्र विलक्षणतेजस्संयोगः अपि असमवायिकः कारणत्वं तत्र न भवति। अकारणगुणपूर्वकं। यतः सुखवत् आत्मा तु कारणं न भवति। यतः आत्मा निरवयवः, अवयवः नास्ति चेत् अवयवस्य गुणाः अवयवेन वर्तन्ते इति वक्तुं कथं शक्यते? अतः अकारणगुणपूर्वकं। सुखं तु प्रत्यक्षं भवति खलु। अतः सुखवत् इति दृष्टान्तं दत्तम्। अतः श्रद्धा पक्ष एतत्तु अस्माभिः सुखवत् अस्माभिः साधितम्। पाकजातं व्यभिचारवारणाय सत्यन्तं पदम्। अत्र प्रथमः अग्निसंयोग असमवायिकारणकत्वाभावे सति इति यदि वदामः, न स्पर्शवद्विशेषगुणः अकारणगुणपूर्वकप्रत्यक्षत्वात् सुखवत् इति वदामः, तत्र व्यभिचारः भवति। व्यभिचारः इत्युक्ते अस्माभिः दृष्टव्यम् अस्ति। हेतुः वस्तु साध्यं मास्तु। तत् साधारणः अनेकान्ततः व्यभिचारः तत्र भवति। अतः पाकदेश अदि अग्निसंयोगः नास्ति। अग्निसंयोगः यत्र असमवायिकारणत्वं नास्ति इति वयं न वदामः, तत्र पाकजातौ तत्र व्यभिचारः भवेत् इति कारणेन प्रथमसिद्धान्तं तत्र उक्तम् आसीत्। पटरूपादौ व्यभिचारवारणाय अकारणगुणपूर्वकेतु। पटरूपम् अस्ति। पटरूपस्य तत्र यदि अकारणगुणपूर्वकं न दत्तं चेत् कथं भवति? तत्र अकारणगुणपूर्वकत्वं नास्ति चेत् शब्दः न स्पर्शवद्विशेषगुणः। अग्निसंयोग असमवायिकारणकत्वाभावे सति प्रत्यक्षत्वात् इति भवति। अकारणगुणपूर्वकं यदि न दत्तं चेत् पटस्य कारणगुणपूर्वकत्वम् अस्ति। पटस्यापि तत्र अग्निसंयोगः न भवति। असमवायिकारणत्वं तत्र न भवति। यतः अग्निसंयोगेन पटः तु दग्धः एव भवति, तद् नश्यति तत्र। अतः अकारणगुणपूर्वकत्वं पटादौ व्यभिचारवारणाय उक्तम् आसीत्। जलपरमाणुरूपादौ व्यभिचारवारणाय प्रत्यक्षेति।
जलपरमाणुः नित्यः अकारणः तत्र वर्तते, अकारणत्वं तत्र वर्तते। तत्र जलेषु पाकः नास्ति, अग्निसंयोगः असमवायिकारणभावमपि वर्तते। स्पर्शवद्विशेषगुणः इति जले यदि जलपरमाणु यदि पश्यामः चेत् नित्येषु नित्यपदार्थेषु तत्र कारणमपि नास्ति, न भवति। अतः तत्र प्रत्यक्षत्वम् इति यदि न वदामः तत्रापि लक्षणं सङ्गच्छति। जलपरमाणुः प्रत्यक्षः न भवति इति कारणं तत्र प्रत्यक्षम् इति पदमपि आवश्यकं भवति। प्रत्यक्षपदोपादानेन जलपरमाणु रूपादि जलपरमाणुषु रूपं न दृश्यते खलु, तत्र व्यभिचारवादिनः प्रत्यक्षपद उपादानं तत्र अस्ति। इदानीं शब्दः किम् इदानीम् अस्माभिः सारितं पृथिव्यां शब्दः नास्ति, तेजसि नास्ति, जले नास्ति, अतः वायौ च नास्ति, चतुर्षु नास्ति इति साधितम् अस्माभिः। इदानीं ग्रन्थकारः किं वदति, शब्दः न दिक्कालमनसानुगुणः विशेषगुणत्वात् रूपवत् यदा रूपत्वादिकं विशेषगुणः तदेव विशेषगुणत्वमिति प्रथममेव स्पर्शत्वात् स्पर्शवद् इति दृष्टान्तेन उक्तम् आसीत् विशेषगुणः इति। शब्दः विशेषगुणः इति उक्तम् आसीत्, स आकाशस्य वैशेषिकः गुणः इति ग्रन्थकारेणापि उक्तम्। अतः शब्दः न दिक् कालमनसां भवति, दिशि काले मनसि च विशेषगुणाः न भवन्ति। कारिकायाम् उक्तमेव आत्मानो भूतवर्गास्य विशेषगुणयोगिनः। यत्र विशेषगुणाः वर्तन्ते चेत् आत्मनि वर्तन्ते, भूतवर्ग पञ्चभूतेषु एव वर्तन्ते। दिक् काल मनसि विशेषगुणः नास्ति, शब्दः विशेषगुणः, अतः तेषामपि सदस्य अन्तर्भावः तत्र चतुर्षु नास्ति, अत्र त्रिषु नास्ति। सप्तद्रव्येषु एतावत्पर्यन्तं शब्दः नास्ति इति साधितम्। यत्र यत्र विशेषगुणः तत्र तत्र दिक्कालमनोगुणत्वाभावः, तत्र विशेषगुणः अस्ति शब्दे, अतः तत्र दिशि वा काले वा मनसि वा गुणत्वाभावः वर्तते। अन्यत् आत्मविशेषगुणः, अष्टमः द्रव्यः यः अवशिष्टः सः आत्मः। आत्मविशेषगुणः नास्ति, तथा आत्मविशेषगुणः बहिरिन्द्रियेण प्रत्यक्षाः न भवन्ति, अन्तरिन्द्रियेणैव अतीन्द्रियाः भवन्ति। अतः बहिरिन्द्रिययोग्यत्वात् रूपवत् यदा रूपं बहिरिन्द्रियेण द्रष्टुं शक्यते तथैव शब्दः अपि श्रोत्रेण प्रत्यक्षः भवति। आत्मनि एवं बहिरिन्द्रियप्रत्यक्षयोग्यत्वं नास्ति इति कारणात् आत्मा अपि शब्दाश्रयत्वं न भवति। अष्टद्रव्याः एतावत् भवन्ति, शब्दाश्रयाः न भवन्ति इति अस्माभिः सारितम्। यत्र यत्र बहिरिन्द्रिययोग्यत्वं तत्र तत्र आत्मगुणत्वाभावः, अत्र आत्मगुणत्वाभावः। आत्मगुणाः बहिरिन्द्रियैः न प्रत्यक्षाः भवन्ति। एवं शब्दाधिकरणं नवमं द्रव्यम् आकाशं शक्यते। एवञ्च अष्टद्रव्येषु यतः द्रव्य शब्दः गुणः, शब्दः विशेषः गुणः, द्रव्यसमवेतः, किन्तु अष्टद्रव्येषु न अन्तर्भावितत्वात् नवमं द्रव्यम् आकाशम् एवं सिद्ध्यते। तदा पूर्वपक्षः वदति न च वायुवेषु सूक्ष्मशब्दक्रमेण वायौ कारणगुणपूर्वकः शब्दः उत्पद्यत, किमर्थम् अतिरिक्तः आकाशः। यदि वयं वदामः वायुवेषु एव सूक्ष्मशब्दप्रकारेण सूक्ष्मः वायुः सूक्ष्मः शब्दः, तीव्रः वायुः तीव्रः शब्दः इति क्रमेण वायौ कारणं संगत्य कारणगुणपूर्वकः शब्दः उत्पद्यते, वायुवेव शब्दः उत्पद्यते। यत्र वायुः लघुः अस्ति तत्र शब्दः अपि लघुः भवेत्, तत्र वायुः गुरुभूतः तत्र शब्दः अपि गुरुभूतः भवेत्। तत्र कारणत्वं वायौ ददामः, तत्र का हानिः इति पूर्वपक्षस्य वादः। तदा सिद्धान्तवादी वदति अयावत् द्रव्यभावित्वेन वायोः विशेषगुणत्वाभावात्, अयावत् द्रव्यभावित्वेन
यावद्द्रव्यभावित्वम् अयावद्द्रव्यभावित्वम् इत्यर्थः पश्यामः। यावद्द्रव्यभावित्वम् इत्युक्ते यावद्द्रव्यं द्रव्यस्य स्थितिः तावत् गुणस्यापि तत्र स्थितिः स्यात्। तदा यावद्द्रव्यभावित्वम्। यदा द्रव्यम् अस्ति किन्तु गुणः नश्यति चेत् तत् अयावद्द्रव्यभावित्वम्। उदाहरणार्थं यदि पश्यामः, यावत्कालद्रव्यस्थितिः तावत्कालस्थितिकत्वं गुणस्य वर्तते चेत् यावद्द्रव्यभावित्वं भवति। यावद् वायुः वाति तावत् स्पर्शस्य स्थितिः। यावद् वायुः तत्र स्पर्शः। वायुः नास्ति चेत्, वायुः नश्यति चेत् स्पर्शः अपि नश्यति, स्पर्शभावः। किन्तु शब्दः तदा वर्तते वा? शब्दस्य आश्रयः कः? स तु सर्वदा वर्तते, सः तु न नित्यः, सः कदापि न नश्यति। किन्तु शब्दः अपि गुणः तु तृतीयक्षणे अवश्यं नश्यति। अतः अयावद्द्रव्यभावित्वं तत्र वर्तते। अयावद्द्रव्यभावित्वेन वायोः विशेषगुणत्वाभावात् तत्र वायोः अयावद्द्रव्यभावित्वेन विशेषगुणत्वं तत्र नास्ति इति कारणात् शब्दः वायौ उत्पादितुं न शक्यते इति सिद्धान्तेन भाषते। इन्द्रियं तु भवेत् श्रोत्रम् एकः सन् उपाधितः इति कार्यः। तथा च शरीरस्य विषयस्य च अभावात् इन्द्रियं दर्शयति। इदानीं पर्यन्तम् अस्माभिः किं दृष्टं? स पुनः त्रिविधा विषयेन्द्रिय शरीरेन्द्रिय विषयभेदात् इत्येव अस्माभिः दृष्टम्। अतः शरीरमपि नास्ति, विषयः अपि नास्ति, क्रमेण सः इन्द्रियं श्रोत्रम् इति वदति। ननु आकाशं लाघवाद् एकं सूत्रं, श्रोत्रं पुरुषभेदात् भिन्नं कथम् आकाशं स्यात् चेत् तत्र तत्र पूर्वपक्षे लाघवात् आकाशं एकमेव इति भवता उक्तम्, अस्माभिः अङ्गीकृतं। तदा श्रोत्रेन्द्रियेणैव खलु शब्दस्य प्रत्यक्षः इति उक्तं। श्रोत्रं पुरुषभेदात् भिन्नं भिन्नं भवति खलु, तदा कथम् आकाशम् एकः स्यात् इति तस्य सन्देहः। तथा सिद्धान्तवादी किं वदति? आकाशः एकः सन्नपि उपाधेः कर्णषष्ठुल्याः भेदात् भिन्नं श्रोत्रात्मकं भवति इत्यर्थः। आकाशः एकः एव, तत्र भेदः नास्ति। उपाधिभेदेन उपाधिवशात् षष्ठुल्याः भेदः अन्तः यः प्रदेशः वर्तते सोऽपि आकाशः एव, तद्भेदादेव भिन्नं भिन्नं श्रोत्रात्मकं तत्र वर्तते इति सिद्धान्तेन वदति। एवम् आकाशं शब्दः, शब्दस्य गुणत्वं, शब्दस्य विशेषगुणत्वं, शब्दस्य द्रव्यसमवेत सिद्धान्तेन साधितम् अस्ति। धन्यवादः। नमः सर्वेभ्यः।